सहस्रदल पद्मस्त कर्णिकावासिनीं पराम् शरत्पार्वणकोटीन्दु प्रभामुष्टिकरां पराम् स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतावाससा ईषद्दास्यां प्रसन्नास्यां शश्वस्तु स्थिरयौवनां सर्वसंपत्प्रदात्रीं च महालक्ष्मीं भजे शुभां ध्यानेनानेन तां ध्यात्या नानागुणसमन्विताम् अस्य श्रीसौभाग्यलक्ष्मीकवच महामन्त्रस्य ब्रह्मऋषिः गायत्री छन्दः श्रीसौभाग्यलक्ष्मी देवता श्रीसौभाग्यलक्ष्मी प्रीत्यर्थे श्रीसौभाग्यलक्ष्मी कवचस्तोत्रजपे विनियोगः महालक्ष्म्याः प्रवक्ष्यामि कवचं सर्वकामदं सर्वपापप्रशमनं दुष्टव्याधिविनाशनं ग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनं पुत्रपौत्रप्रजननं विवाहप्रदमिष्टदं चोरारिहरिजपता मखिलेप्सितदायकं सावधानमना भूत्वा शृणुत्वं सुखसत्तमा अनेकजन्मसंसिद्धिं लभ्यं मुक्तिफलं प्रदं धनधान्यमहाराज्य सर्वसौभाग्यकल्पकं सकृत्स्मरणमात्रेण महालक्ष्मी प्रसीदति क्षीराब्धिमध्ये पद्मानां कानने मणिमण्डपे तन्मध्ये सुस्थितां देवीं मनीषी जनसेविताम् सुस्नातां पुष्पसुरभि क्लुटिलालकबन्धनां पूर्णेन्दुबिम्बवदना मर्धचन्द्रललाटिकां इन्दीवरेक्षणां कामकोदण्डभुवनेश्वरीं तिलप्रसवसंस्पर्धी नासिकालाङ्कृतां श्रियं कुन्दकुट्मलदन्तां तां हन्दूकाधरपल्लवां दर्पणाकारविमला कपोलद्वितयोज्ज्वलां रत्नताटङ्कविलसत् कर्णद्वितीयसुन्दरां माङ्गल्याभरणोपेतां कम्बुकण्ठीं जगत्प्रसूं तारहारी मणिहारी कुचकुम्भविभूषितां रत्नाङ्गदादिविलसत् करपद्मचतुष्टयां कमले च सुप्रत्यध्यामृभयं दधतीं परं रोमराजिकलाचारु
भुग्ननाभितलोदरी पट्टुवस्त्र समुद्भासी सुनिताम्बादिलक्षणाम् काञ्चनस्तम्भ विभ्राज द्वरसूरु सुशोभिताम् स्मरकाहालिका गर्व हरिजङ्घाम् हरिप्रियाम् कमरीवृष्टसदृशा पादाभ्याम् चन्द्रसन्निभाम् पंकजोदरलावण्या सुंदरांघ्रितलां श्रियं सर्वाभरण संयुक्तां सर्वलक्षणलक्षितां पितामह महाप्रीतां नित्यतृप्तां हरिप्रियां नित्यं कारुण्यललितां कस्तूरीलेपिताङ्गिकां सर्वमन्त्रमयीं लक्ष्मीं श्रुतिशास्त्रस्वरूपिणीं परब्रह्ममयीं देवीं पद्मनाभकुटुम्बिनीं एवं ध्यात्या महालक्ष्मीं पटे तत्कवचं वरं एवं ध्यात्या महालक्ष्मीं पटे तत्कवचं वरम् सहस्रदलपद्मस्त कर्णिकावासिनीं परां शरत्पार्वणकोटीन्दु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतावाससा ईषद्दास्यां प्रसन्नास्यां शश्वत्सुस्थिरयौवनां सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभाम् ध्यानेन तां ध्यात्या नानागुणसमन्विताम् अस्य श्रीसौभाग्यलक्ष्मीकवच महामन्त्रस्य ब्रह्मऋषिः गायत्री छन्दः श्रीसौभाग्यलक्ष्मी देवता श्रीसौभाग्यलक्ष्मी प्रीत्यर्थे श्रीसौभाग्यलक्ष्मी कवचस्तोत्रजपे विनियोगः महालक्ष्म्याः प्रवक्ष्यामि कवचं सर्वकामदं सर्वपापप्रशमनम् दुष्टव्याधिविनाशनम् ग्रहपीडाप्रशमनम् ग्रहारिष्टप्रभञ्जनम् दुष्टमृत्युप्रशमनम् दुष्टदारिद्र्यनाशनम् पुत्रपौत्रप्रजननम् विवाहप्रदमिष्टदम् चोरारिहरिजपता मखिलेप्सितदायकम् सावधानमना भूत्वा शृणुत्वं सुखसत्तमा अनेकजन्मसंसिद्धिं लभ्यं मुक्तिफलं प्रदम् धनधान्यमहाराज्या सर्वसौभाग्यकल्पकम् सकृत्स्मरणमात्रेण
महालक्ष्मी प्रसीदति। क्षीराब्धिमध्ये पद्मानां कानने मणिमण्डपे तन्मध्ये सुस्थितां देवीं मनीषी जनसेविताम्। सुस्नातां पुष्पसुरभि क्लुटिलालकबन्धनां पूर्णेन्दुबिम्बवदना मध्यचन्द्रललाटिकां इन्दीवरेक्षणां कामकोदण्डभुवनेश्वरीं तिलप्रसवसंस्पर्धी नासिकालाङ्कृतां श्रियं। कुन्दकुट्मलदन्तां तां हन्दूकाधरपल्लवां दर्पणाकारविमला कपोलद्वितयोज्ज्वलां। रत्नताटङ्कविलसत् कर्णद्वितीयसुन्दरां माङ्गल्याभरणोपेतां कम्बुकण्ठीं जगत्प्रसूं। तारहारी मणिहारी कुचकुम्भविभूषितां रत्नाङ्गदादिविलसत् करपद्मचतुष्टयां। कमले च सुप्रत्यध्यामृभयं दधतीं परम् रोमराजिकलाचारु भुग्ननाभितलोदरी पट्टुवस्त्रसमुद्भासी सुनिताम्बादिलक्षणां काञ्चनस्तम्भविभ्राज द्वरसूरुसुशोभितां। स्मरकाहालिका गर्व हरिजङ्घां हरिप्रियां कमरीवृष्टसदृशा पादाभ्यां चन्द्रसन्निभां। पङ्कजोदरलावण्या सुन्दराङ्घ्रितलां श्रियं सर्वाभरणसंयुक्तां सर्वलक्षणलक्षितां। पितामहमहाप्रीतां नित्यतृप्तां हरिप्रियां नित्यं कारुण्यललितां कस्तूरिलेपिताङ्गिकां सर्वमन्त्रमयीं लक्ष्मीं श्रुतिशास्त्रस्वरूपिणीं परब्रह्ममयीं देवीं पद्मनाभकुटुम्बिनीं। एवं ध्यात्या महालक्ष्मीं पटे तत्कवचं वरम् एवं ध्यात्या महालक्ष्मीं पटे तत्कवचं वरम्।